ఓం నమో వెంకటేశాయ. అందరికీ నమస్కారం. ఈరోజు వీడియో గురు గీత ద్వితీయోధ్యాయः. ఓం అథ ద్వితీయోధ్యాయः. ధ్యానం శృణు మహాదేవి సర్వానందప్రదాయకం సర్వసౌఖ్యకరం చైవ భుక్తిముక్తిప్రదాయకం శ్రీమత్పరం బ్రహ్మ గురుం స్మరామి శ్రీమత్పరం బ్రహ్మ గురుం భజామి శ్రీమత్పరం బ్రహ్మ గురుం వదామి శ్రీమత్పరం బ్రహ్మ గురుం నమామి. ఓం బ్రహ్మానందం పరమసుఖదం కేవలం జ్ఞానమూర్తిం ద్వంద్వాతీతం గగనసదృశం తత్వమస్యాదిలక్ష్యం ఏకం నిత్యం విమలమచలం సర్వధీ సాక్షిభూతం భావాతీతం త్రిగుణరహితం సద్గురుం తం నమామి. హృదం భుజే కన్నికమధ్య సంస్థే సింహాసనే సంస్థితదివ్యమూర్తిం ధ్యాయేద్గురుం చంద్రకళాప్రకాశం సచ్చిత్సుఖాభీష్టవరం దధానం శ్వేతాంబరం శ్వేతవిలేపపుష్పం ముక్తావిభూషం ముదితం ద్వినేత్రం వామాంకపీఠస్థితదివ్యశక్తిం మందస్మితం పూర్ణకృపానిధానం ఆనందమానందకరం ప్రసన్నం జ్ఞానస్వరూపం నిజభావయుక్తం యోగీంద్రమేఢ్యం భవరోగవైద్యం శ్రీమద్గురుం నిత్యమహం నమామి. వందే గురూణాం చరణారవిందం సందర్శితస్వాత్మసుఖావబోధే జనస్య ఏ జాంగలికాయమానే సంసారహాలాహలమోహశాంత్యై యస్మిన్ సృష్టిస్థితిధ్వంసనిగ్రహానుగ్రహాత్మకం కృత్యం పంచవిధం శశ్వద్భాసతే తం గురుం భజేత్. పాదాబ్జే సర్వసంసారాదావకాలానలం స్వకే బ్రహ్మరంధ్రే స్థితాంభోజ మధ్యస్థం చంద్రమండలం అకధాదిత్రిరేఖాబ్జే సహస్రదళమండలే హంసపార్శ్వత్రికోణే చ స్మరేత్తన్మధ్యగం గురుం నిత్యం శుద్ధం నిరాభాసం నిరాకారం నిరంజనం నిత్యబోధం చిదానందం గురుం బ్రహ్మ నమామ్యహం. సకలభువనసృష్టిః కల్పితాశేషసృష్టిः నిఖిలనిగమదృష్టిः సత్పదాదైకసృష్టిः అతద్గణపరమేష్టిः సత్పదాదైకదృష్టిः భవగుణపరమేష్టిర్మోక్షమార్గైకదృష్టిः. సకలభువనరంగస్థాపనాస్తంభయష్టిः సకరుణరసవృష్టిः సత్వమాలా సమష్టిः సకలసమయసృష్టిः సచ్చిదానందదృష్టిः నివసతు మయి నిత్యం శ్రీగురోర్దివ్యదృష్టిः. న గురోరధికం న గురోరధికం న గురోరధికం న గురోరధికం శివశాసనతః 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 శివశాసనతః. ఇదమేవ శివం ఇదమేవ శివం ఇదమేవ శివం ఇదమేవ శివం హరిశాసనతో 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 హరిశాసనతః.
विदितं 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 विजनं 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 विधिशासनतो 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 विधिशासनतः एवं विधं गुरुं ध्यात्वा ज्ञानमुत्पद्यते स्वयं तदा गुरुपदेशेन मुक्तोऽहमिति भावयेत् गुरुपदिष्टमार्गेण मनःशुद्धिं तु कारयेत् अनित्यं खण्डयेत् सर्वं यत्किञ्चिदात्मगोचरं ज्ञेयं सर्वं प्रतीतं च ज्ञानं च मन उच्यते ज्ञानं ज्ञेयं समं कुर्यान्नान्यः पन्था द्वितीयकः किमत्र बहुनोक्तेन शास्त्रकोटिशतैरपि दुर्लभा चित्तविश्रान्तिः विना गुरुकृपां परां करुणाखड्गपातेन छित्त्वा पाशाष्टकं शिशोः सम्यगानन्दजनकः सद्गुरुः शोभिधीयते एवं श्रुत्वा महादेवी गुरुनिन्दां करोति यः स याति नरकान् घोरान् यावच्चन्द्रदिवाकरौ यावत् कल्पान्तको देहस्तावद्देवि गुरुं स्मरेत् गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि वा भवेत् हुङ्कारेण न वक्तव्यं प्राज्ञशेष्यै कदाचन गुरोरग्र न वक्तव्यमसत्यं तु कदाचन गुरुं त्वं कृत्य हुङ्कृत्य गुरुसान्निध्यभाषणः अरण्ये निर्जले देशे सम्भवेत् ब्रह्मराक्षसः अद्वैतं भावयेन्नित्यं सर्वावस्थासु सर्वदा कदाचिदपि नो कुर्यादद्वैतं गुरुसन्निधौ दृश्यविश्रुतिपर्यन्तं कुर्याद् गुरुपदार्चनं तादृशस्यैव कैवल्यं न च तद्व्यतिरेकिणः अपि सम्पूर्णतत्त्वज्ञो गुरुत्यागी भवेद्यदा भवत्येव हि तस्यान्तकाले विक्षेपमुत्कटम् गुरुकार्यं न लङ्घेत नापृष्ट्वा कार्यमाचरेत् न ह्युत्तिष्ठेद्धिसे नत्वा गुरुसद्भावशोभितः गुरौ सति स्वयं देवी परेषां तु कदाचन उपदेशं न वै कुर्यात् तथा चेद्राक्षसो भवेत् न गुरोराश्रमे कुर्यात् दुष्पानं परिसर्पणं दीक्षाव्याख्या प्रभुत्वादि गुरोराज्ञां न कारयेत् नोपाश्रयं च पर्यकं न च पादप्रसारणं नाङ्गभोगादिकं कुर्यान्न लीलामपरामपि गुरूणां सदसद्वापि यदुक्तं तन्न लङ्घयेत् कुर्वन्नाज्ञां दिवा रात्रौ दासवन्निवसेद्गुरो अदत्तं न गुरोर्द्रव्यम् उपभुञ्जीत कर्हिचित् दत्ते च रङ्कवद्ग्राह्यं प्राणोऽप्येतेन लभ्यते पादुकाशनशय्यादि गुरुणा यदभीष्टितं नमस्कुर्वीत तत्सर्वं पादाभ्यां न स्पृशेत् क्वचित् गच्छतः पृष्ठतो गच्छेत् गुरुच्छायां न लङ्घयेत् नोल्बणं धारयेद्वेषं नालङ्कारांस्ततोल्बणान् गुरुनिन्दाकरं दृष्ट्वा धावयेदथवासयेत्
स्थानं वा तत्परित्याज्यं जिह्वाच्छेदाक्षमो यदि नोच्छिष्टं कस्यचिद्देयं गुरोराज्ञां न च त्यजेत् कृत्स्नमुच्छिष्टमादाय हविरिव भक्ष्यये स्वयं नानृतं नाप्रियं चैव न गर्वं नापि वा बहु न नियोगपरं ब्रूयात् गुरोराज्ञां विभावयेत् प्रभो देवकुलेशानां स्वामिन् राजन् कुलेश्वर इति सम्बोधनैर्भीतो गुरुभावेन सर्वदा मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि कालमृत्युभयाद्वापि गुरुः संत्राति पार्वती अशक्ता हि सुराद्याश्च ह्यशक्ताः मुनयस्तथा गुरुशापोपपन्नस्य रक्षणाय च कुत्रचित् मन्त्रराजमिदं देवी गुरुरित्यक्षरद्वयं स्मृतिवेदपुराणानां सारमेव न संशयः सत्कारमानपूजार्थं दण्डकाशयधारणः स सन्न्यासी न वक्तव्यः सन्न्यासी ज्ञानतत्परः विजानन्ति महावाक्यं गुरोच्चरणसेवया ते वै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणः नित्यं ब्रह्म निराकारं निर्गुणं बोधयेत् परं भासयन् ब्रह्मभावं च दीपो दीपान्तरं यथा नित्यं ब्रह्म निराकारं निर्गुणं सत्यचिद्घनं यः साक्षात् कुरुते लोके गुरुत्वं तस्य शोभते गुरुप्रसादतः स्वात्मान्यात्मा रामनिरीक्षणात् समतामुक्तिमार्गेण स्वात्मज्ञानं प्रवर्तते आब्रह्मस्तम्भपर्यन्तं परमात्मस्वरूपकं स्थावरं जङ्गमं चैव प्रणमामि जगन्मयं वन्देऽहं सच्चिदानन्दं भावातीतं जगद्गुरुं नित्यं पूर्णं निराकारं निर्गुणं स्वात्मसंस्थितं परात्परतरं ध्यायेत् नित्यमानन्दकारकं हृदयाकाशमध्यस्थं शुद्धस्फटिकसन्निभं स्फाटिके स्फाटिकं रूपं दर्पणे दर्पणो यथा तथात्मनि चिदाकारम् आनन्दं सोऽहमित्युता अङ्गुष्ठमात्रं पुरुषं ध्यायेच्छ चिन्मयं हृदि तत्र स्फुरति यो भावः शृणु तत्कथयामि ते अजोऽहममरोऽहं च अनादिनिधनो ह्यहम् अविकारश्चिदानन्दो ह्यणीयान् महतो महान् अपूर्वमपरं नित्यं स्वयं ज्योतिर्निरामयं विरजं परमाकाशं ध्रुवमानन्दमव्ययम् अगोचरं तथा गम्यं नामरूपविवर्जितं निशब्दं तु विजानीय स्वभावात् ब्रह्म पार्वती यथा गन्धस्वभावत्वं कर्पूरकुसुमादिषु शीतोष्णत्वस्वभावत्वं तथा ब्रह्माणि शाश्वतं यथा निजस्वभावेन कुण्डले कटकादयः सुवर्णत्वेन तिष्ठन्ति तथाहं ब्रह्म शाश्वतं स्वयं तथा विधो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटो भृङ्ग इव ध्यानाद्यथा भवति तादृशः
गुरुध्यानं तथा कृत्वा स्वयं ब्रह्ममयो भवेत्। पिण्डे पदे तथा रूपे मुक्तास्ते नात्र संशयः। श्रीपार्वती उवाच पिण्डं किन्तु महादेवा पदं किं समुदाहृतं। रूपातीतं च रूपं किं एतदाख्याहि शङ्कर। श्रीमहादेव उवाच पिण्डं कुण्डलिनी शक्तिः पदं हंसमुदाहृतं। रूपं बिन्दुरिति ज्ञेयं रूपातीतं निरञ्जनं। पिण्डे मुक्ताः पदे मुक्ता रूपे मुक्ता वरानने। रूपातीते तु ये मुक्तास्ते मुक्ता नात्र संशयः। गुरुर्ध्यानेनैव नित्यं देहि ब्रह्ममयो भवेत्। स्थितश्च यत्र कुत्रापि मुक्तोऽसौ नात्र संशयः। ज्ञानं वैराग्यमैश्वर्यं यशस्विस्वमुदाहृतं। षड्गुणैश्वर्ययुक्तो हि भगवान् श्रीगुरुः प्रिये। गुरुः शिवो गुरुर्देवो गुरुर्बन्धुः शरीरिणां। गुरुरात्मा गुरुर्जीवो गुरोरन्यन्न विद्यते। एकाकी निःस्पृहः शान्तश्चिन्तासूयादिवर्जितः। बाल्यभावेन यो भाति ब्रह्मज्ञानी स उच्यते। न सुखं वेदशास्त्रेषु न सुखं मन्त्रयन्त्रके। गुरोः प्रसादादन्यत्र सुखं नास्ति महीतले। चार्वाकवैष्णवमते सुखं प्राभाकरे नहि। गुरोः पादान्तिके यद्वत् सुखं वेदान्तसम्मतं। न तत्सुखं सुरेन्द्रस्य न सुखं चक्रवर्तिनां। यत्सुखं वीतरागस्य मुनेरेकान्तवासिनः। नित्यं ब्रह्मरसं पीत्वा तृप्तो यः परमात्मनि। इन्द्रं च मन्यते तुच्छं नृपाणां तत्र का कथा। यतः परमकैवल्यं गुरुमार्गेण वै भवेत्। गुरुभक्तिरतः कार्या सर्वदा मोक्षकाङ्क्षिभिः। एक एवाद्वितीयोऽहं गुरुवाक्येन निश्चितः। एवमभ्यस्यता नित्यं न सेव्यं वै वनान्तरम्। अभ्यासान्निमिषेणैव समाधिमधिगच्छति। आजन्मजनितं पापं तत्क्षणादेव नश्यति। किमावाहनमव्यक्ते व्यापके किं विसर्जनम्। अमूर्ते च कथं पूजा कथं ध्यानं निरामये। गुरुर्विष्णुः सत्त्वमयो राजसश्चतुराननः। तामसो रुद्ररूपेण सृजत्यवतिहन्ति च। स्वयं ब्रह्ममयो भूत्वा तत्परं चावलोकयेत्। परात् परतरं नान्यत् सर्वगं तन्निरामयम्। तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितः। एकाकी निःस्पृहः शान्तः स्थातव्यं तत्प्रसादतः। लब्धं वा धनलब्धं वा स्वल्पं वा बहुलं तथा। निष्कामेनैव भोक्तव्यं सदा सन्तुष्टमानसः। सर्वज्ञपदमित्याहुर्देही सर्वमयो भुवि। सदानन्दः सदा शान्तो रमते यत्र कुत्रचित्। यत्रैव तिष्ठते सोऽपि सदेशः पुण्यभाजनः। मुक्तस्य लक्षणं देवि तवाग्रे कथितं मया।
उपदेशस्त्वयं देवी गुरुमार्गेण मुक्तिदः गुरुभक्तिस्तथात्यन्ता कर्तव्या वै मनीषिभिः नित्ययुक्ताश्रयः सर्व वेदकृत् सर्ववेदकृत् स्वपरज्ञानदाता च तं वन्दे गुरुमीश्वरम् यद्यप्यधीता निगमाः षडङ्गा आगमः प्रिये अध्यात्मादीनि शास्त्राणि ज्ञानं नास्ति गुरुं विना शिवपूजारतो वापि विष्णुपूजारतोऽथवा गुरुतत्त्वविहीनश्चेत् तत्सर्वं व्यर्थमेव हि शिवस्वरूपमज्ञात्वा शिवपूजा कृता यदि सा पूजा नाममात्रं स्याच्चित्रदीप इव प्रिये सर्वं स्यात् सफलं कर्म गुरुदीक्षा प्रभावतः गुरुलाभात् सर्वलाभो गुरुहीनस्तु बालिशः गुरुहीनः पशुः कीटः पतङ्गो वक्तुमर्हति शिवरूपं स्वरूपं च न जानाति यत् स्वयं तस्मात् सर्वप्रयत्नेन सर्वसङ्गविवर्जितः विहाय शास्त्रजालानि गुरुमेव समाश्रयेत् निरस्तसर्वसन्देहो एकीकृत्य सुदर्शनं रहस्यं यो दर्शयति भजामि गुरुमीश्वरम् ज्ञानहीनो गुरुस्त्याज्यो मिथ्यावादी विडम्बकः स्वविश्रान्तिं न जानाति परशान्तिं करोति किं शिलायाः किं परं ज्ञानं शिलासङ्घप्रतारणे स्वयं तत्त्वं न जानाति परं निस्तारयेत् कथं न वन्दनीयास्ते कष्टं दर्शनात् भ्रान्तिकारकाः वर्जयेत्तान् गुरून् दूरे धीरस्य तु समाश्रयेत् पाषण्डिनः पापरताः नास्तिकां भेदबुद्धयः स्त्रीलम्पटा दुराचाराः कृतघ्ना भकवृत्तयः कर्मभ्रष्टा क्षमानष्टा निन्द्यतर्कैश्च वादिनः कामिनः क्रोधिनश्चैव हिंस्राचण्डाः शठस्तथा ज्ञानलुप्ता न कर्तव्या महापापास्तथा प्रिये येभ्यो भिन्नो गुरुः सेव्यः एकभक्त्या विचार्य च शिष्यादन्यत्र देवेसि न वदेद्यस्य कस्यचित् नराणां च फलप्राप्तौ भक्तिरेव हि कारणम् गूढो दृढश्च प्रीतश्च मौनेन सुसमाहितः सकृत्कामागतो वापि पञ्चधा गुरुरीरितः सर्वं गुरुमुखाल्लब्धं सफलं पापनाशनं यद्यदात्महितं वस्तु तत्तद्द्रव्यं न वञ्चयेत् गुरुदेवार्पणं वस्तु तेन तुष्टोऽस्मि सुव्रते श्रीगुरोः पादुकां मुद्रां मूलमन्त्रं च गोपयेत् नतास्मि तेनाधपदारविन्दं बुद्धीन्द्रियप्राणमनोवचोभिः यच्चिन्त्यते भावित आत्मयुक्तौ मुमुक्षिभिः कर्ममयोपशान्तये अनेन यद्भवेत् कार्यं
तद्वदामि तव प्रिये लोकोपकारकं देवी लौकिकं तु विवर्जयेत् लौकिकाद्धर्मतो याति ज्ञानहीनो भवनवे ज्ञानभावे च यत्सर्वं कर्म शाम्यति इमां तु भक्तिभावेन पठेद्वै शृणुयादपि लिखित्वा यत्प्रदानेन तत्सर्वं फलमश्नुते गुरुगीतामिमां देवी हृदि नित्यं विभावय महाव्याधिगतैर्दुःखैः सर्वदा प्रजपेन्मुदा गुरुगीताक्षरैकैकं मन्त्रराजमिदं प्रिये अन्ये च विविधाः मन्त्राः कलां नार्हन्ति षोडशीम् अनन्तफलमाप्नोति गुरुगीता जपेन तु सर्वपापहरा देवी सर्वदारिद्र्यनाशिनी अकालमृत्युहरा चैव सर्वसङ्कटनाशिनी यक्षराक्षसभूतादि चोरव्याघ्रविघातिनी सर्वोपद्रवकुष्ठादि दुष्टदोषनिवारिणी यत्फलं गुरुसान्निध्यात् तत्फलं पठनात् भवेत् महाव्याधिहरा सर्व विभूतेः सिद्धिदा भवेत् अथवा मोहने वस्ये स्वयमेव जपेत् सदा कुशदूर्वासने देवी ह्यासने शुभ्रकम्बले उपविश्य ततो देवी जपेदेकाग्रमानसः शुक्लं सर्वत्र वै प्रोक्तं वश्ये रक्तासनं प्रिये पद्मासने जपे नित्यं शान्तिवश्यकरं परं वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भवः मेदिन्यां दुःखमाप्नोति काष्ठे भवति निष्फलम् कृष्णाजिने ज्ञानसिद्धिः मोक्षश्रीव्याघ्रचर्मणि कुशासने ज्ञानसिद्धिः सर्वसिद्धिस्तु कम्बले आग्नेयां कर्षणं चैव वायव्यां शत्रुनाशनं नैऋत्यां दर्शनं चैव ईशान्यां ज्ञानमेव च उदग्मुखः शान्तिजाप्ये वश्ये पूर्वमुखस्तथा याम्ये तु मारणं प्रोक्तं पश्चिमे च धनागमः मोहनं सर्वभूतानां बन्धमोक्षकरं परं देवराजप्रियकरं राजानं वशमानयेत् मुखस्तम्भकरं चैव गुणानां च विवर्धनं दुष्कर्मनाशनं चैव तथा सत्कर्मसिद्धिदम् असिद्धं साधयेत् कार्यं नवग्रहभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकं मोहशान्तिकरं चैव बन्धमोक्षकरं परं स्वरूपज्ञाननिलयं गीताशास्त्रमिदं शिवे यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चयं नित्यं सौभाग्यदं पुण्यं तापत्रयकुलापहं सर्वशान्तिकरं नित्यं तथा वन्ध्यासुपुत्रदम् अवैधव्यकरं स्त्रीणां सौभाग्यस्य विवर्धनम् आयुरारोग्यमैश्वर्यं पुत्रपौत्रविवर्धनं
निष्कामजापि विधवा पठेन्मोक्षमवाप्नुयात् अवैधव्यं सकामातु लभते चान्यजन्मनि सर्वदुःखमयं विघ्नं नाशयेत्तापहारकं सर्वपापप्रशमनं धर्मकामार्थमोक्षदं यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितम् काम्यानां कामधेनुर्वै कल्पते कल्पपादपः चिन्तामणिश्चिन्तितस्य सर्वमङ्गलकारकं लिखित्वा पूजयेद्यस्तु मोक्षश्रियमवाप्नुयात् गुरुभक्तिर्विशेषेण जायते हृदि सर्वदा जपन्ति शाक्ताः सौराश्च गाणपत्याश्च वैष्णवाः शैवाः पाशुपताः सर्वे सत्यं सत्यं न संशयः इति श्रीस्कन्दपुराणे उत्तरखण्डे उमामहेश्वरसंवादे श्रीगुरुगीतायां द्वितीयोऽध्यायः। ఓం తస్సత్ సర్వం శ్రీకృష్ణార్పణమస్తు. ప్లీజ్ సబ్స్క్రైబ్, ప్లీజ్ లైక్, షేర్, కామెంట్. మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం. ధన్యవాదములు.